श्रीलक्ष्मी अष्टोत्तर शतनाम स्तोत्रम्। ॐ देव्यो वाच देवदेव महादेवा त्रिकालज्ञ महेश्वरा करुणाकर देवेशा भक्तानुग्रहकारका अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यात् गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरान्तानां निधीनां नित्यदायकम् समस्तदेव संसेव्या मणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहिता मना शृणु। अस्य श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्र महामन्त्रस्य महालक्ष्मीः देवता क्लीं बीजं भुवनेश्वरी शक्तिः श्री महालक्ष्मी प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां शुधगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् प्रकृतिं विकृतिं विद्यां सर्वभूताहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचां पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुदां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहपदां बुद्धिमनगां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकाविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिराम् इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपावेश्मागतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्याद्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोददे कमलकोमलगर्भगौरी
लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्रिकालं योजपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्याद्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम्। येन श्रियमवाप्नोति कोटिजन्मादरिद्रतः। येन श्रियमवाप्नोति कोटिजन्मादरिद्रतः। भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम्। अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यामोचनं नाम स्तोत्रमम्भापरं शतम्। येन श्रियमवाप्नोति कोटिजन्मादरिद्रतः। भुक्त्वा तो विपुलान् भोगा न स्यात् सायुज्यमाप्नुयात्। प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये। पटं स्तु चिन्तद्देवीं सर्वाभरणभूषितम्।